त्वं हि ब्रह्मैव साक्षात् परमुरु महिमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्य नन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेर्विकसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्ता स्फूर्तिप्रियत्वामकमखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्मापि भक्तिस्त्रितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगे अधिकारः शब्दानां कर्मयोगस्त्वयि विनिहितो एतु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यमीषां ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् नाखगो नारगो वा आविष्टं मां तु दैवात् भवजलनिधिपोतायिते मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरपि न यः केवलज्ञानलुब्धाः क्लिश्यन्तेऽतीव सिद्धिं बहुतरजनुषाम् अन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भगवत् प्रापको वर्धता मे ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन्ने गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वद्ध्याने पोहतुल्या पनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु शक्यं तदपि वशयितुं त्वत्कृपा चारुताभ्यां निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजस्तान् पुष्णीयां भक्तिमेव
त्वयि हृदयगते मंक्षु नङ्क्ष्यन्ति सङ्गाः कश्चित् क्लेशार्जितार्चक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहा वा चेतो मे दुःखहेतुस्तदिह गुणगणं भावयत्सर्वकारी त्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशीं चित्तशान्तिम् एलः प्रागुर्वशीं प्रत्यतिविवशमनाः सेवमानश्चिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन्ते त्वद्भक्तिं प्राप्य पूर्णसुखतरमचरत् तद्वदुद्धूय सङ्गं भक्तोत्तंसं क्रियामां पवन पुरपते हन्त मे रुन्दिरोगान् श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द आनन्दचिन्मयने शरणं श्रीचोट्टानिक्कर भगवती अम्मये शरणं नारायण अखिलगुरोर्भगवन् नमस्ते।